श्रीगणेशकीलकस्तोत्र। दक्ष उवाच गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकं मंत्रादीनां विशेषेण सिद्धिदं पूर्णभावतः। मुद्गल उवाच कीलकेन विहीनाश्च मंत्रा नैव सुखप्रदाः। आदौ कीलकमेवं वै पठित्वा जपमाचरेत् तदा वीर्ययुता मंत्रा नाना सिद्धिप्रदायकाः भवन्ति नात्र संदेहः। कथयामि यथा श्रुतं समादिष्टं चांगिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद। छन्दरिष्यादिन्यासाश्च कुर्यादादौ तथा परान् एकाक्षरस्येव दक्ष षडङ्गानाचरेत् सुधीः। ततो ध्यायेत् गणेशानं ज्योतिरूपधरं परं मनोवाणी विहीनं च चतुर्भुज विराजितं। शुण्डादण्डमुखं पूर्णं द्रष्टुं नैव प्रशक्यते विद्या विद्या समायुक्तं विभूतिभिरुपासितम्। एवं ध्यात्वा गणेशानं मानसः पूजयेत् पृथक् पंचोपचारकैर्दक्ष ततो जपं समाचरेत्। 21 वारं तु जपं कुर्यात् प्रजापते। ततः स्तोत्रं समुच्चार्य पश्चात् सर्वं समाचरेत्। रूपं बलं श्रियं देहि यशो वीर्यं गजानन मेधां प्रज्ञां तथा कीर्तिं विघ्नराज नमोस्तुते। यदा देवादयः सर्वे कुण्ठिता दैत्यपहकृताः तदा त्वं तान्यहत्य स्म करोषे वीर्यसंयुतान्। तथा मन्त्रा गणेशान् कुण्ठिताश्च दुरात्मभिः शापैश्च तान् सवीर्यास्ते कुरुस्व तं नमो नमः। शक्तयः कुण्ठिताः सर्वाः स्मरणेन त्वया प्रभो ज्ञानयुक्तः सवीर्याश्च कृता विघ्नेश ते नमः। चराचरं जगत् सर्वं सत्ताहीनं यदा भवेत् त्वया सत्तायुतं ढुण्ढे स्मरणेन कृतं च ते। तत्त्वानि वीर्यहीनानि यदा जातानि विघ्नप स्मृत्या ते वीर्ययुक्तानि पुनर्जातानि ते नमः। ब्रह्माणि योगहीनानि जातानि स्मरणेन ते यदा पुनर्गणेशान् योगयुक्तानि ते नमः। इत्यादि विविधं सर्वं स्मरणेन च ते प्रभो सत्तायुक्तं बभूवैव विघ्नेशाय नमो नमः। तथा मन्त्रा गणेशान् वीर्यहीना बभूविरे स्मरणेन पुनर्ढुण्ढे वीर्ययुक्तान् कुरुस्वते। सर्वं सत्ता समायुक्तं मन्त्रपूजादिकं प्रभो मम नाम्ना भवतु ते वक्रतुण्डाय ते नमः। उत कीलय महामन्त्रान् जपेन स्तोत्रपाठतः सर्वसिद्धिप्रदा मन्त्रा भवन्तो तत्प्रसादतः। गणेशाय नमस्तुभ्यं हेरम्बायेकदन्तिने स्वानन्दवासिने तुभ्यं ब्रह्मणस्पतये नमः। गणेशकीलकमिदं कथितं ते प्रजापते शिवप्रोक्तं तु मन्त्राणामुतकीलनकरं परं यः पठिष्यन्ति भावेन जप्त्वा ते मन्त्रमुत्तमं स सर्वसिद्धिमाप्नोति नानामन्त्रसमुद्भवाम्। एनं त्यक्त्वा गणेशस्य मन्त्रं जपति नित्यदा स सर्वफलहीनश्च जायते नात्र संशयः। सर्वसिद्धिकरं प्रोक्तं कीलकं परमाद्भुतं पुराणेन स्वयं शम्भुर मन्त्रजां सिद्धिमालभत्। विष्णुर्ब्रह्मादयो देवा मुनयो योगिनः परे अनेन मन्त्रसिद्धिं ते लेभिरे च प्रजापते। एलः कीलकमाद्यं वै कृत्वा मन्त्रपरायणः
गतः स्वानन्दपूर्यां स भक्तराजो बभूवः। शस्त्रीको जडदेहेन ब्रह्माण्डमवलोक्य तु गणेशदर्शनेनैव ज्योतिरूपो बभूवः। दक्ष उवाच एलो जडशरीरस्थः कथं देवादिकैर्युतं ब्रह्माण्डं सददर्शैव तन्मे वद कुतूहलं। पुण्यराशिः स्वयं साक्षान्नरकादीन् महामते अपश्च कथं सोऽपि पापि दर्शनयोग्यकान्। मुद्गल उवाच विमानस्थः स्वयं राजा कृपया तान् ददर्शः। गणेशानां जडस्थश्च शिवविष्णुमुखान् प्रभो स्वानन्दगे विमाने ये संस्थितास्ते शुभाशुभे। योगरूपतया सर्वे दक्ष पश्यन्ति चाञ्जसा एतत्ते कथितं सर्व मैलस्य चरितं शुभं। यः शृणोति स वै मर्त्यः भुक्तिं मुक्तिं लभेत् ध्रुवम्। गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः। मुद्गल उवाच कीलकेन विहीनाश्च मन्त्रा नैव सुखप्रदाः। आदौ कीलकमेवं वै पठित्वा जपमाचरेत् तदा वीर्ययुता मन्त्रा नानासिद्धिप्रदायकाः भवन्ति नात्र सन्देहः। कथयामि यथा श्रुतं समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद। छन्दरिष्यादिन्यासाश्च कुर्यादादौ तथा परान् एकाक्षरस्येव दक्ष षडङ्गानाचरेत् सुधीः। ततो ध्यायेत् गणेशानं ज्योतिरूपधरं परं मनोवाणी विहीनं च चतुर्भुज विराजितं। शुण्डादण्डमुखं पूर्णं द्रष्टुं नैव प्रशक्यते विद्यासमायुक्तं विभूतिभिरुपासितम्। एवं ध्यात्वा गणेशानं मानसः पूजयेत् पृथक् पंचोपचारकैर्दक्ष ततो जपं समाचरेत्। 21 वारं तु जपं कुर्यात् प्रजापते। ततः स्तोत्रं समुच्चार्य पश्चात् सर्वं समाचरेत्। रूपं बलं श्रियं देहि यशो वीर्यं गजानन मेधां प्रज्ञां तथा कीर्तिं विघ्नराज नमोऽस्तुते। यदा देवादयः सर्वे कुण्ठिता दैत्यपहकृताः तदा त्वं तान्यहत्य स्म करोषि वीर्यसंयुतान्। तथा मन्त्रा गणेशान् कुण्ठिताश्च दुरात्मभिः शापैश्च तान् सवीर्यास्ते कुरुस्व तं नमो नमः। शक्तयः कुण्ठिताः सर्वाः स्मरणेन त्वया प्रभो ज्ञानयुक्तः सवीर्याश्च कृता विघ्नेश ते नमः। चराचरं जगत् सर्वं सत्ताहीनं यदा भवेत् त्वया सत्तायुतं ढुण्ढे स्मरणेन कृतं च ते। तत्त्वानि वीर्यहीनानि यदा जातानि विघ्नप स्मृत्या ते वीर्ययुक्तानि पुनर्जातानि ते नमः। ब्रह्माणि योगहीनानि जातानि स्मरणेन ते यदा पुनर्गणेशान् योगयुक्तानि ते नमः। इत्यादि विविधं सर्वं स्मरणेन च ते प्रभो सत्तायुक्तं बभूवैव विघ्नेशाय नमो नमः। तथा मन्त्रा गणेशान् वीर्यहीना बभूविरे स्मरणेन पुनर्ढुण्ढे वीर्ययुक्तान् कुरुस्वते। सर्वं सत्ता समायुक्तं मन्त्रपूजादिकं प्रभो मम नाम्ना भवतु ते वक्रतुण्डाय ते नमः। उत कीलय महामन्त्रान् जपेन स्तोत्रपाठतः सर्वसिद्धिप्रदा मन्त्रा भवन्तो तत्प्रसादतः। गणेशाय नमस्तुभ्यं हेरम्बाय एकदन्तिने
स्वानन्दवासिने तुभ्यं ब्रह्मणस्पतये नमः। गणेशकीलकमिदं कथितं ते प्रजापते शिवप्रोक्तं तु मन्त्राणामुतकीलनकरं परं यः पठिष्यन्ति भावेन जप्त्वा ते मन्त्रमुत्तमं स सर्वसिद्धिमाप्नोति नानामन्त्रसमुद्भवाम्। एनं त्यक्त्वा गणेशस्य मन्त्रं जपति नित्यदा स सर्वफलहीनश्च जायते नात्र संशयः। सर्वसिद्धिकरं प्रोक्तं कीलकं परमाद्भुतं पुराणेन स्वयं शम्भुर्मन्त्रजां सिद्धिमालभत्। विष्णुर्ब्रह्मादयो देवा मुनयो योगिनः परे अनेन मन्त्रसिद्धिं ते लेभिरे च प्रजापते। एलः कीलकमाद्यं वै कृत्वा मन्त्रपरायणः गतः स्वानन्दपुर्यां स भक्तराजो बभूवः। शस्त्रीको जडदेहेन ब्रह्माण्डमवलोक्य तु गणेशदर्शनेनैव ज्योतिरूपो बभूवः। दक्ष उवाच एलो जडशरीरस्थः कथं देवादिकैर्युतं ब्रह्माण्डं सददर्शेव तन्मे वद कुतूहलं। पुण्यराशिः स्वयं साक्षान्नरकादीन् महामते अपश्च कथं सोऽपि पापि दर्शनयोग्यकान्। मुद्गल उवाच विमानस्थः स्वयं राजा कृपया तान् ददर्शः गणेशानां जडस्थश्च शिवविष्णुमुखान् प्रभो। स्वानन्दगे विमाने ये संस्थितास्ते शुभाशुभे योगरूपतया सर्वे दक्ष पश्यन्ति चाञ्जसा। एतत्ते कथितं सर्वमेलस्य चरितं शुभं यः शृणोति स वै मर्त्यः भुक्तिं मुक्तिं लभेत् ध्रुवम्। गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकं मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः। मुद्गल उवाच कीलकेन विहीनाश्च मन्त्रा नैव सुखप्रदाः आदौ कीलकमेवं वै पठित्वा जपमाचरेत् तदा वीर्ययुता मन्त्रा नानासिद्धिप्रदायकाः भवन्ति नात्र सन्देहः। कथयामि यथा श्रुतं समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद। छन्दरिष्यादिन्यासाश्च कुर्यादादौ तथा परान् एकाक्षरस्येव दक्ष षडङ्गानाचरेत् सुधीः। ततो ध्यायेत् गणेशानं ज्योतिरूपधरं परं मनोवाणी विहीनं च चतुर्भुज विराजितं शुण्डादण्डमुखं पूर्णं द्रष्टुं नैव प्रशक्यते। विद्यासमायुक्तं विभूतिभिरुपासितम् एवं ध्यात्वा गणेशानं मानसः पूजयेत् पृथक् पंचोपचारकैर्दक्ष ततो जपं समाचरेत्। 21 वारं तु जपं कुर्यात् प्रजापते ततः स्तोत्रं समुच्चार्य पश्चात् सर्वं समाचरेत्। रूपं बलं श्रियं देहि यशो वीर्यं गजानन मेधां प्रज्ञां तथा कीर्तिं विघ्नराज नमोऽस्तुते। यदा देवादयः सर्वे कुण्ठिता दैत्यपहकृताः तदा त्वं तान्यहत्य स्म करोषि वीर्यसंयुतान्। तथा मन्त्रा गणेशान् कुण्ठिताश्च दुरात्मभिः शापैश्च तान् सवीर्यास्ते कुरुस्व तं नमो नमः। शक्तयः कुण्ठिताः सर्वाः स्मरणेन त्वया प्रभो ज्ञानयुक्तः सवीर्याश्च कृता विघ्नेश ते नमः। चराचरं जगत् सर्वं सत्ताहीनं यदा भवेत् त्वया सत्तायुतं ढुण्ढे स्मरणेन कृतं च ते। तत्त्वानि वीर्यहीनानि यदा जातानि विघ्नप
स्मृत्या ते वीर्ययुक्तानि पुनर्जातानि ते नमः। ब्रह्माणि योगहीनानि जातानि स्मरणेन ते यदा पुनर्गणेशान् योगयुक्तानि ते नमः। इत्यादि विविधं सर्वं स्मरणेन च ते प्रभो सत्तायुक्तं बभूवैव विघ्नेशाय नमो नमः। तथा मन्त्रा गणेशान् वीर्यहीना बभूविरे स्मरणेन पुनर्ढुण्ढे वीर्ययुक्तान् कुरुस्वते। सर्वं सत्ता समायुक्तं मन्त्रपूजादिकं प्रभो मम नाम्ना भवतु ते वक्रतुण्डाय ते नमः। उत कीलय महामन्त्रान् जपेन स्तोत्रपाठतः सर्वसिद्धिप्रदा मन्त्रा भवन्तो तत्प्रसादतः। गणेशाय नमस्तुभ्यं हेरम्बायेकदन्तिने स्वानन्दवासिने तुभ्यं ब्रह्मणस्पतये नमः। गणेशकीलकमिदं कथितं ते प्रजापते शिवप्रोक्तं तु मन्त्राणामुतकीलनकरं परं यः पठिष्यन्ति भावेन जप्त्वा ते मन्त्रमुत्तमं स सर्वसिद्धिमाप्नोति नानामन्त्रसमुद्भवाम्। एनं त्यक्त्वा गणेशस्य मन्त्रं जपति नित्यदा स सर्वफलहीनश्च जायते नात्र संशयः। सर्वसिद्धिकरं प्रोक्तं कीलकं परमाद्भुतं पुराणेन स्वयं शम्भुर्मन्त्रजां सिद्धिमालभत्। विष्णुर्ब्रह्मादयो देवा मुनयो योगिनः परे अनेन मन्त्रसिद्धिं ते लेभिरे च प्रजापते। एलः कीलकमाद्यं वै कृत्वा मन्त्रपरायणः गतः स्वानन्दपुर्यां स भक्तराजो बभूवः। शस्त्रीको जडदेहेन ब्रह्माण्डमवलोक्य तु गणेशदर्शनेनैव ज्योतिरूपो बभूवः। दक्ष उवाच एलो जडशरीरस्थः कथं देवादिकैर्युतं ब्रह्माण्डं सददर्शैव तन्मे वद कुतूहलं। पुण्यराशिः स्वयं साक्षान्नरकादीन् महामते अपश्च कथं सोऽपि पापि दर्शनयोग्यकान्। मुद्गल उवाच विमानस्थः स्वयं राजा कृपया तान् ददर्शः गणेशानां जडस्थश्च शिवविष्णु मुखान् प्रभो स्वानन्दगे विमाने ये संस्थितास्ते शुभाशुभे योगरूपतया सर्वे दक्ष पश्यन्ति चाञ्जसा। एतत्ते कथितं सर्वमेलस्य चरितं शुभं यः शृणोति स वै मर्त्यः भुक्तिं मुक्तिं लभेत् ध्रुवम्। गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकं मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः। मुद्गल उवाच कीलकेन विहीनाश्च मन्त्रा नैव सुखप्रदाः आदौ कीलकमेवं वै पठित्वा जपमाचरेत् तदा वीर्ययुता मन्त्रा नानासिद्धिप्रदायकाः भवन्ति नात्र सन्देहः। कथयामि यथा श्रुतं समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद। छन्दरिष्यादिन्यासाश्च कुर्यादादौ तथा परान् एकाक्षरस्येव दक्ष षडङ्गानाचरेत् सुधीः। ततो ध्यायेत् गणेशानं ज्योतिरूपधरं परं मनोवाणी विहीनं च चतुर्भुज विराजितं शुण्डादण्डमुखं पूर्णं द्रष्टुं नैव प्रशक्यते। विद्या समायुक्तं विभूतिभिरुपासितम् एवं ध्यात्वा गणेशानं मानसः पूजयेत् पृथक् पंचोपचारकैर्दक्ष ततो जपं समाचरेत्। 21 वारं तु जपं कुर्यात् प्रजापते
ततः स्तोत्रं समुच्चार्य पश्चात् सर्वं समाचरेत्। रूपं बलं श्रियं देहि यशो वीर्यं गजानन, मेधां प्रज्ञां तथा कीर्तिं विघ्नराज नमोऽस्तु ते। यदा देवादयः सर्वे कुण्ठिता दैत्यपहकृताः तदा त्वं तान्यहत्य स्म करोषे वीर्यसंयुतान्। तथा मन्त्रा गणेशान् कुण्ठिताश्च दुरात्मभिः शापैश्च तान् सवीर्यास्ते कुरुस्व तं नमो नमः। शक्तयः कुण्ठिताः सर्वाः स्मरणेन त्वया प्रभो, ज्ञानयुक्तः सवीर्याश्च कृता विघ्नेश ते नमः। चराचरं जगत् सर्वं सत्ताहीनं यदा भवेत् त्वया सत्तायुतं ढुण्ढे स्मरणेन कृतं च ते। तत्त्वानि वीर्यहीनानि यदा जातानि विघ्नप, स्मृत्या ते वीर्ययुक्तानि पुनर्जातानि ते नमः। ब्रह्माणि योगहीनानि जातानि स्मरणेन ते, यदा पुनर्गणेशान् योगयुक्तानि ते नमः। इत्यादि विविधं सर्वं स्मरणेन च ते प्रभो, सत्तायुक्तं बभूवैव विघ्नेशाय नमो नमः। तथा मन्त्रा गणेशान् वीर्यहीना बभूविरे, स्मरणेन पुनर्ढुण्ढे वीर्ययुक्तान् कुरुस्वते। सर्वं सत्ता समायुक्तं मन्त्रपूजादिकं प्रभो, मम नाम्ना भवतु ते वक्रतुण्डाय ते नमः। उत कीलय महामन्त्रान् जपेन स्तोत्रपाठतः, सर्वसिद्धिप्रदा मन्त्रा भवन्तो तत्प्रसादतः। गणेशाय नमस्तुभ्यं हेरम्बायेकदन्तिने, स्वानन्दवासिने तुभ्यं ब्रह्मणस्पतये नमः। गणेशकीलकमिदं कथितं ते प्रजापते, शिवप्रोक्तं तु मन्त्राणामुतकीलनकरं परं। यः पठिष्यन्ति भावेन जप्त्वा ते मन्त्रमुत्तमं, स सर्वसिद्धिमाप्नोति नानामन्त्रसमुद्भवाम्। एनं त्यक्त्वा गणेशस्य मन्त्रं जपति नित्यदा, स सर्वफलहीनश्च जायते नात्र संशयः। सर्वसिद्धिकरं प्रोक्तं कीलकं परमाद्भुतं, पुराणेन स्वयं शम्भुर्मन्त्रजां सिद्धिमालभत्। विष्णुर्ब्रह्मादयो देवा मुनयो योगिनः परे, अनेन मन्त्रसिद्धिं ते लेभिरे च प्रजापते। एलः कीलकमाद्यं वै कृत्वा मन्त्रपरायणः, गतः स्वानन्दपुर्यां स भक्तराजो बभूवः। शस्त्रीको जडदेहेन ब्रह्माण्डमवलोक्य तु, गणेशदर्शनेनैव ज्योतिरूपो बभूवः। दक्ष उवाच एलो जडशरीरस्थः कथं देवादिकैर्युतं, ब्रह्माण्डं सददर्शैव तन्मे वद कुतूहलं। पुण्यराशिः स्वयं साक्षान्नरकादीन् महामते, अपश्च कथं सोऽपि पापि दर्शनयोग्यकान्। मुद्गल उवाच विमानस्थः स्वयं राजा कृपया तान् ददर्शः, गणेशानां जडस्थश्च शिवविष्णो मुखान् प्रभो। स्वानन्दगे विमाने ये संस्थितास्ते शुभाशुभे, योगरूपतया सर्वे दक्ष पश्यन्ति चाञ्जसा। एतत्ते कथितं सर्वमेलस्य चरितं शुभं, यः शृणोति स वै मर्त्यः भुक्तिं मुक्तिं लभेत् ध्रुवम्। गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकं, मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः। मुद्गल उवाच कीलकेन विहीनाश्च मन्त्रा नैव सुखप्रदाः, आदौ कीलकमेवं वै पठित्वा जपमाचरेत्। तदा वीर्ययुता मन्त्रा नानासिद्धिप्रदायकाः भवन्ति नात्र सन्देहः।
कथयामि यथा श्रुतं समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद छन्दरिष्यादिन्यासाश्च कुर्यादादौ तथा परान् एकाक्षरस्येव दक्ष षडङ्गानाचरेत् सुधीः ततो ध्यायेत् गणेशानं ज्योतिरूपधरं परं मनोवाणी विहीनं च चतुर्भुजविराजितं शुण्डादण्डमुखं पूर्णं द्रष्टुं नैव प्रशक्यते विद्यासमायुक्तं विभूतिभिरुपासितम् एवं ध्यात्वा गणेशानं मानसः पूजयेत् पृथक् पंचोपचारकैर्दक्ष ततो जपं समाचरेत् 21 वारं तु जपं कुर्यात् प्रजापते ततः स्तोत्रं समुच्चार्य पश्चात् सर्वं समाचरेत् रूपं बलं श्रियं देहि यशो वीर्यं गजानन मेधां प्रज्ञां तथा कीर्तिं विघ्नराज नमोस्तुते यदा देवादयः सर्वे कुण्ठिता दैत्यपहकृताः तदा त्वं तान्यहत्य स्म करोषि वीर्यसंयुतान् तथा मन्त्रा गणेशान् कुण्ठिताश्च दुरात्मभिः शापैश्च तान् सवीर्यास्ते कुरुस्व तं नमो नमः शक्तयः कुण्ठिताः सर्वाः स्मरणेन त्वया प्रभो ज्ञानयुक्तः सवीर्याश्च कृता विघ्नेश ते नमः चराचरं जगत् सर्वं सत्ताहीनं यदा भवेत् त्वया सत्तायुतं ढुण्ढे स्मरणेन कृतं च ते तत्त्वानि वीर्यहीनानि यदा जातानि विघ्नप स्मृत्या ते वीर्ययुक्तानि पुनर्जातानि ते नमः ब्रह्माणि योगहीनानि जातानि स्मरणेन ते यदा पुनर्गणेशान् योगयुक्तानि ते नमः इत्यादि विविधं सर्वं स्मरणेन च ते प्रभो सत्तायुक्तं बभूवैव विघ्नेशाय नमो नमः तथा मन्त्रा गणेशान् वीर्यहीना बभूविरे स्मरणेन पुनर्ढुण्ढे वीर्ययुक्तान् कुरुस्वते सर्वं सत्ता समायुक्तं मन्त्रपूजादिकं प्रभो मम नाम्ना भवतु ते वक्रतुण्डाय ते नमः उत कीलय महामन्त्रान् जपेन स्तोत्रपाठतः सर्वसिद्धिप्रदा मन्त्रा भवन्तो तत्प्रसादतः गणेशाय नमस्तुभ्यं हेरम्बायेकदन्तिने स्वानन्दवासिने तुभ्यं ब्रह्मणस्पतये नमः गणेशकीलकमिदं कथितं ते प्रजापते शिवप्रोक्तं तु मन्त्राणामुतकीलनकरं परं यः पठिष्यन्ति भावेन जप्त्वा ते मन्त्रमुत्तमं स सर्वसिद्धिमाप्नोति नानामन्त्रसमुद्भवाम् एनं त्यक्त्वा गणेशस्य मन्त्रं जपति नित्यदा स सर्वफलहीनश्च जायते नात्र संशयः सर्वसिद्धिकरं प्रोक्तं कीलकं परमाद्भुतं पुराणेन स्वयं शम्भुर् मन्त्रजां सिद्धिमालभत् विष्णुर्ब्रह्मादयो देवा मुनयो योगिनः परे अनेन मन्त्रसिद्धिं ते लेभिरे च प्रजापते एलः कीलकमाद्यं वै कृत्वा मन्त्रपरायणः गतः स्वानन्दपूर्यां स भक्तराजो बभूवः शस्त्रीको जडदेहेन ब्रह्माण्डमवलोक्य तु गणेशदर्शनेनैव ज्योतिरूपो बभूवः दक्ष उवाच एलो जडशरीरस्थः कथं देवादिकैर्युतं ब्रह्माण्डं सददर्शेव तन्मे वद कुतूहलं पुण्यराशिः स्वयं साक्षान्नरकादीन् महामते अपश्च कथं सोऽपि पापि दर्शनयोग्यकान् मुद्गल उवाच विमानस्थः स्वयं राजा
कृपया तान् ददर्शः गणेशानां जडस्थश्च शिवविष्णुमुखान् प्रभो स्वानन्दगे विमाने ये संस्थितास्ते शुभाशुभे योगरूपतया सर्वे दक्ष पश्यन्ति चाञ्जसा एतत्ते कथितं सर्व मेलस्य चरितं शुभं यः शृणोति स वैमर्त्यः भुक्तिं मुक्तिं लभेत् ध्रुवम् गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः मुद्गल उवाच कीलकेन विहीनाश्च मन्त्रा नैव सुखप्रदाः आदौ कीलकमेवं वै पठित्वा जपमाचरेत् तदा वीर्ययुता मन्त्रा नानासिद्धिप्रदायकाः भवन्ति नात्र सन्देहः कथयामि यथा श्रुतं समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद छन्दरिष्यादिन्यासाश्च कुर्यादादौ तथा परान् एकाक्षरस्येव दक्ष षडङ्गानाचरेत् सुधीः ततो ध्यायेत् गणेशानं ज्योतिरूपधरं परं मनोवाणी विहीनं च चतुर्भुज विराजितं शुण्डादण्डमुखं पूर्णं द्रष्टुं नैव प्रशक्यते विद्या विभूतिभिरुपासितम् एवं ध्यात्वा गणेशानं मानसः पूजयेत् पृथक् पंचोपचारकैर्दक्ष ततो जपं समाचरेत् 21 वारं तु जपं कुर्यात् प्रजापते ततः स्तोत्रं समुच्चार्य पश्चात् सर्वं समाचरेत् रूपं बलं श्रियं देहि यशो वीर्यं गजानन मेधां प्रज्ञां तथा कीर्तिं विघ्नराज नमोऽस्तुते यदा देवादयः सर्वे कुण्ठिता दैत्यपः कृताः तदा त्वं तान्यहत्य स्म करोषि वीर्यसंयुतान् तथा मन्त्रा गणेशान् कुण्ठिताश्च दुरात्मभिः शापैश्च तान् सवीर्यास्ते कुरुस्व तं नमो नमः शक्तयः कुण्ठिताः सर्वाः स्मरणेन त्वया प्रभो ज्ञानयुक्तः सवीर्याश्च कृता विघ्नेश ते नमः चराचरं जगत् सर्वं सत्ताहीनं यदा भवेत् त्वया सत्तायुतं ढुण्ढे स्मरणेन कृतं च ते तत्त्वानि वीर्यहीनानि यदा जातानि विघ्नप स्मृत्या ते वीर्ययुक्तानि पुनर्जातानि ते नमः ब्रह्माणि योगहीनानि जातानि स्मरणेन ते यदा पुनर्गणेशान् योगयुक्तानि ते नमः इत्यादि विविधं सर्वं स्मरणेन च ते प्रभो सत्तायुक्तं बभूवैव विघ्नेशाय नमो नमः तथा मन्त्रा गणेशान् वीर्यहीना बभूविरे स्मरणेन पुनर्ढुण्ढे वीर्ययुक्तान् कुरुस्वते सर्वं सत्ता समायुक्तं मन्त्रपूजादिकं प्रभो मम नाम्ना भवतु ते वक्रतुण्डाय ते नमः उत कीलय महामन्त्रान् जपेन स्तोत्रपाठतः सर्वसिद्धिप्रदा मन्त्रा भवन्तो तत्प्रसादतः गणेशाय नमस्तुभ्यं हेरम्बायेकदन्तिने स्वानन्दवासिने तुभ्यं ब्रह्मणस्पतये नमः गणेशकीलकमिदं कथितं ते प्रजापते शिवप्रोक्तं तु मन्त्राणामुतकीलनकरं परं यः पठिष्यन्ति भावेन जप्त्वा ते मन्त्रमुत्तमं स सर्वसिद्धिमाप्नोति नानामन्त्रसमुद्भवाम् एनं त्यक्त्वा गणेशस्य मन्त्रं जपति नित्यदा स सर्वफलहीनश्च जायते नात्र संशयः सर्वसिद्धिकरं प्रोक्तं कीलकं परमाद्भुतं
पुराणेन स्वयं शम्भुर्मन्त्रजां सिद्धिमालभत् विष्णुर्ब्रह्मादयो देवा मुनयो योगिनः परे अनेन मन्त्रसिद्धिं ते लेभिरे च प्रजापते एलः कीलकमाद्यं वै कृत्वा मन्त्रपरायणः गतः स्वानन्दपुर्यां स भक्तराजो बभूवः शस्त्रीको जडदेहेन ब्रह्माण्डमवलोक्य तु गणेशदर्शनेनैव ज्योतिरूपो बभूवः दक्ष उवाच एलो जडशरीरस्थः कथं देवादिकैर्युतं ब्रह्माण्डं सददर्शैव तन्मे वद कुतूहलं पुण्यराशिः स्वयं साक्षान्नरकादीन् महामते अपश्च कथं सोऽपि पापि दर्शनयोग्यकान् मुद्गल उवाच विमानस्थः स्वयं राजा कृपया तान् ददर्शः गणेशानां जडस्थश्च शिवविष्णु मुखान् प्रभो स्वानन्दगे विमाने ये संस्थितास्ते शुभाशुभे योगरूपतया सर्वे दक्ष पश्यन्ति चाञ्जसा एतत्ते कथितं सर्व मैलस्य चरितं शुभं यः शृणोति स वै मर्त्यः भुक्तिं मुक्तिं लभेत् ध्रुवं गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकं मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः मुद्गल उवाच कीलकेन विहीनाश्च मन्त्रा नैव सुखप्रदाः आदौ कीलकमेवं वै पठित्वा जपमाचरेत् तदा वीर्ययुता मन्त्रा नानासिद्धिप्रदायकाः भवन्ति नात्र सन्देहः कथयामि यथा श्रुतम् समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद छन्दरिष्यादिन्यासाश्च कुर्यादादौ तथा परान् एकाक्षरस्येव दक्ष षडङ्गानाचरेत् सुधीः ततो ध्यायेत् गणेशानं ज्योतिरूपधरं परम् मनोवाणी विहीनं च चतुर्भुज विराजितं शुण्डादण्डमुखं पूर्णं द्रष्टुं नैव प्रशक्यते विद्यासमायुक्तं विभूतिभिरुपासितम् एवं ध्यात्वा गणेशानं मानसः पूजयेत् पृथक् पञ्चोपचारकैर्दक्ष ततो जपं समाचरेत् 21 वारं तु जपम कुर्यात् प्रजापते ततः स्तोत्रम समुच्चार्य पश्चात् सर्वं समाचरेत् रूपं बलं श्रियं देहि यशो वीर्यं गजानन मेधां प्रज्ञां तथा कीर्तिं विघ्नराज नमोस्तुते यदा देवादयः सर्वे कुण्ठिता दैत्यपहकृताः तदा त्वं तान्यहत्य स्म करोषे वीर्यसंयुतान् तथा मन्त्रा गणेशान् कुण्ठिताश्च दुरात्मभिः शापैश्च तान् सवीर्यास्ते कुरुस्व तं नमो नमः शक्तयः कुण्ठिताः सर्वाः स्मरणेन त्वया प्रभो ज्ञानयुक्तः सवीर्याश्च कृता विघ्नेश ते नमः चराचरं जगत् सर्वं सत्ताहीनं यदा भवेत् त्वया सत्तायुतं ढुण्ढे स्मरणेन कृतं च ते तत्त्वानि वीर्यहीनानि यदा जातानि विघ्नप स्मृत्या ते वीर्ययुक्तानि पुनर्जातानि ते नमः ब्रह्माणि योगहीनानि जातानि स्मरणेन ते यदा पुनर्गणेशान् योगयुक्तानि ते नमः इत्यादि विविधं सर्वं स्मरणेन च ते प्रभो सत्तायुक्तं बभूवैव विघ्नेशाय नमो नमः तथा मन्त्रा गणेशान् वीर्यहीना बभूविरे स्मरणेन पुनर्ढुण्ढे वीर्ययुक्तान् कुरुस्वते सर्वं सत्ता समायुक्तं मन्त्रपूजादिकं प्रभो
मम नाम्ना भवतु ते वक्रतुण्डाय ते नमः। उत कीलय महामन्त्रान् जपेन स्तोत्रपाठतः सर्वसिद्धिप्रदा मन्त्रा भवन्तो तत्प्रसादतः। गणेशाय नमस्तुभ्यं हेरम्बायेकदन्तिने स्वानन्दवासिने तुभ्यं ब्रह्मणस्पतये नमः। गणेशकीलकमिदं कथितं ते प्रजापते शिवप्रोक्तं तु मन्त्राणामुत्कीलनकरं परं यः पठिष्यन्ति भावेन जप्त्वा ते मन्त्रमुत्तमं स सर्वसिद्धिमाप्नोति नानामन्त्रसमुद्भवाम्। एनं त्यक्त्वा गणेशस्य मन्त्रं जपति नित्यदा स सर्वफलहीनश्च जायते नात्र संशयः। सर्वसिद्धिकरं प्रोक्तं कीलकं परमाद्भुतं पुराणेन स्वयं शम्भुर मन्त्रजां सिद्धिमालभत्। विष्णुर्ब्रह्मादयो देवा मुनयो योगिनः परे अनेन मन्त्रसिद्धिं ते लेभिरे च प्रजापते। एलः कीलकमाद्यं वै कृत्वा मन्त्रपरायणः गतः स्वानन्दपुर्यां स भक्तराजो बभूवः। शस्त्रीको जडदेहेन ब्रह्माण्डमवलोक्य तु गणेशदर्शनेनैव ज्योतिरूपो बभूवः। दक्ष उवाच एलो जडशरीरस्थः कथं देवादिकैर्युतं ब्रह्माण्डं सददर्शेव तन्मे वद कुतूहलं। पुण्यराशिः स्वयं साक्षान्नरकादीन् महामते अपश्च कथं सोऽपि पापि दर्शनयोग्यकान्। मुद्गल उवाच विमानस्थः स्वयं राजा कृपया तान् ददर्शः गणेशानां जडस्थश्च शिवविष्णु मुखान् प्रभो। स्वानन्दगे विमाने ये संस्थितास्ते शुभाशुभे योगरूपतया सर्वे दक्ष पश्यन्ति चाञ्जसा। एतत्ते कथितं सर्वमेलस्य चरितं शुभं यः शृणोति स वै मर्त्यः भुक्तिं मुक्तिं लभेत् ध्रुवम्। गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकं मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः। मुद्गल उवाच कीलकेन विहीनाश्च मन्त्रा नैव सुखप्रदाः आदौ कीलकमेवं वै पठित्वा जपमाचरेत् तदा वीर्ययुता मन्त्रा नानासिद्धिप्रदायकाः भवन्ति नात्र सन्देहः। कथयामि यथा श्रुतं समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद। छन्दरिष्यादिन्यासाश्च कुर्यादादौ तथा परान् एकाक्षरस्येव दक्ष षडङ्गानाचरेत् सुधीः। ततो ध्यायेत् गणेशानं ज्योतिरूपधरं परं मनोवाणी विहीनं च चतुर्भुज विराजितं शुण्डादण्डमुखं पूर्णं द्रष्टुं नैव प्रशक्यते। विद्यासमायुक्तं विभूतिभिरुपासितम् एवं ध्यात्वा गणेशानं मानसः पूजयेत् पृथक् पंचोपचारकैर्दक्ष ततो जपं समाचरेत्। 21 वारं तु जपं कुर्यात् प्रजापते। ततः स्तोत्रं समुच्चार्य पश्चात् सर्वं समाचरेत्। रूपं बलं श्रियं देहि यशो वीर्यं गजानन मेधां प्रज्ञां तथा कीर्तिं विघ्नराज नमोऽस्तुते। यदा देवादयः सर्वे कुण्ठिता दैत्यपहकृताः तदा त्वं तान्यहत्य स्म करोषि वीर्यसंयुतान्। तथा मन्त्रा गणेशान् कुण्ठिताश्च दुरात्मभिः शापैश्च तान् सवीर्यास्ते कुरुस्व तं नमो नमः। शक्तयः कुण्ठिताः सर्वाः स्मरणेन त्वया प्रभो
ज्ञानयुक्तः सवीर्याश्च कृता विघ्नेश ते नमः। चराचरं जगत सर्वं सत्ताहीनं यदा भवेत् त्वया सत्तायुतं ढुण्ढे स्मरणेन कृतं च ते। तत्त्वानि वीर्यहीनानि यदा जातानि विघ्नप स्मृत्या ते वीर्ययुक्तानि पुनर्जातानि ते नमः। ब्रह्माणि योगहीनानि जातानि स्मरणेन ते यदा पुनर्गणेशान योगयुक्तानि ते नमः। इत्यादि विविधं सर्वं स्मरणेन च ते प्रभो सत्तायुक्तं बभूवैव विघ्नेशाय नमो नमः। तथा मंत्रा गणेशान वीर्यहीना बभूविरे स्मरणेन पुनर्ढुण्ढे वीर्ययुक्तान् कुरुस्वते। सर्वं सत्ता समायुक्तं मंत्रपूजादिकं प्रभो मम नाम्ना भवतु ते वक्रतुण्डाय ते नमः। उत कीलय महामन्त्रान् जपेन स्तोत्रपाठतः सर्वसिद्धिप्रदा मन्त्रा भवन्तो तत्प्रसादतः। गणेशाय नमस्तुभ्यं हेरम्बायेकदन्तिने स्वानन्दवासिने तुभ्यं ब्रह्मणस्पतये नमः। गणेशकीलकमिदं कथितं ते प्रजापते शिवप्रोक्तं तु मन्त्राणामुतकीलनकरं परं यः पठिष्यन्ति भावेन जप्त्वा ते मन्त्रमुत्तमं स सर्वसिद्धिमाप्नोति नानामन्त्रसमुद्भवाम्। एनं त्यक्त्वा गणेशस्य मन्त्रं जपति नित्यदा स सर्वफलहीनश्च जायते नात्र संशयः। सर्वसिद्धिकरं प्रोक्तं कीलकं परमाद्भुतं पुराणेन स्वयं शम्भुर् मन्त्रजां सिद्धिमालभत्। विष्णुर्ब्रह्मादयो देवा मुनयो योगिनः परे अनेन मन्त्रसिद्धिं ते लेभिरे च प्रजापते। एलः कीलकमाद्यं वै कृत्वा मन्त्रपरायणः गतः स्वानन्दपुर्यां स भक्तराजो बभूवः। शस्त्रीको जडदेहेन ब्रह्माण्डमवलोक्य तु गणेशदर्शनेनैव ज्योतिरूपो बभूवः। दक्ष उवाच एलो जडशरीरस्थः कथं देवादिकैर्युतं ब्रह्माण्डं सददर्शेव तन्मे वद कुतूहलं। पुण्यराशिः स्वयं साक्षान्नरकादीन् महामते अपश्च कथं सोऽपि पापि दर्शनयोग्यकान्। मुद्गल उवाच विमानस्थः स्वयं राजा कृपया तान् ददर्शः गणेशानां जडस्थश्च शिवविष्णु मुखान् प्रभो स्वानन्दगे विमाने ये संस्थितास्ते शुभाशुभे योगरूपतया सर्वे दक्ष पश्यन्ति चाञ्जसा। एतत्ते कथितं सर्वमेलस्य चरितं शुभं यः शृणोति स वै मर्त्यः भुक्तिं मुक्तिं लभेत् ध्रुवम्। गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकं मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः। मुद्गल उवाच कीलकेन विहीनाश्च मन्त्रा नैव सुखप्रदाः आदौ कीलकमेवं वै पठित्वा जपमाचरेत् तदा वीर्ययुता मन्त्रा नानासिद्धिप्रदायकाः भवन्ति नात्र सन्देहः। कथयामि यथा श्रुतं समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद। छन्दरिष्यादिन्यासाश्च कुर्यादादौ तथा परान् एकाक्षरस्येव दक्ष षडङ्गानाचरेत् सुधीः। ततो ध्यायेत् गणेशानं ज्योतिरूपधरं परं मनोवाणी विहीनं च चतुर्भुज विराजितं शुण्डादण्डमुखं पूर्णं द्रष्टुं नैव प्रशक्यते।
विद्या विद्या समायुक्तं विभूतिभिरुपासितं एवं ध्यात्वा गणेशानं मानसः पूजयेत् पृथक् पंचोपचारकैर्दक्ष ततो जपम समाचरेत् एकविंशतिवारं तु जपम कुर्यात् प्रजापते ततः स्तोत्रम समुच्चार्य पश्चात् सर्वं समाचरेत् रूपं बलं श्रियं देहि यशो वीर्यं गजानन मेधां प्रज्ञां तथा कीर्तिं विघ्नराज नमोस्तुते यदा देवादयः सर्वे कुण्ठिता दैत्यपः कृताः तदा त्वं तान्यहत्य स्म करोषे वीर्यसंयुतान् तथा मन्त्रा गणेशान् कुण्ठिताश्च दुरात्मभिः शापैश्च तान् सवीर्यास्ते कुरुस्व तं नमो नमः शक्तयः कुण्ठिताः सर्वाः स्मरणेन त्वया प्रभो ज्ञानयुक्तः सवीर्याश्च कृता विघ्नेश ते नमः चराचरं जगत् सर्वं सत्ताहीनं यदा भवेत् त्वया सत्तायुतं ढुण्ढे स्मरणेन कृतं च ते तत्त्वानि वीर्यहीनानि यदा जातानि विघ्नप स्मृत्या ते वीर्ययुक्तानि पुनर्जातानि ते नमः ब्रह्माणि योगहीनानि जातानि स्मरणेन ते यदा पुनर्गणेशान् योगयुक्तानि ते नमः इत्यादि विविधं सर्वं स्मरणेन च ते प्रभो सत्तायुक्तं बभूवैव विघ्नेशाय नमो नमः तथा मन्त्रा गणेशान् वीर्यहीना बभूविरे स्मरणेन पुनर्ढुण्ढे वीर्ययुक्तान् कुरुस्वते सर्वं सत्ता समायुक्तं मन्त्रपूजादिकं प्रभो मम नाम्ना भवतु ते वक्रतुण्डाय ते नमः उत कीलय महामन्त्रान् जपेन स्तोत्रपाठतः सर्वसिद्धिप्रदा मन्त्रा भवन्तो तत्प्रसादतः गणेशाय नमस्तुभ्यं हेरम्बायेकदन्तिने स्वानन्दवासिने तुभ्यं ब्रह्मणस्पतये नमः गणेशकीलकमिदं कथितं ते प्रजापते शिवप्रोक्तं तु मन्त्राणामुतकीलनकरं परं यः पठिष्यन्ति भावेन जप्त्वा ते मन्त्रमुत्तमं स सर्वसिद्धिमाप्नोति नानामन्त्रसमुद्भवाम् एनं त्यक्त्वा गणेशस्य मन्त्रं जपति नित्यदा स सर्वफलहीनश्च जायते नात्र संशयः सर्वसिद्धिकरं प्रोक्तं कीलकं परमाद्भुतं पुराणेन स्वयं शम्भुर मन्त्रजां सिद्धिमालभत् विष्णुर्ब्रह्मादयो देवा मुनयो योगिनः परे अनेन मन्त्रसिद्धिं ते लेभिरे च प्रजापते एलः कीलकमाद्यं वै कृत्वा मन्त्रपरायणः गतः स्वानन्दपुर्यां स भक्तराजो बभूवः शस्त्रीको जडदेहेन ब्रह्माण्डमवलोक्य तु गणेशदर्शनेनैव ज्योतिरूपो बभूवः दक्ष उवाच एलो जडशरीरस्थः कथं देवादिकैर्युतं ब्रह्माण्डं सददर्शैव तन्मे वद कुतूहलं पुण्यराशिः स्वयं साक्षान्नरकादीन् महामते अपश्च कथं सोऽपि पापि दर्शनयोग्यकान् मुद्गल उवाच विमानस्थः स्वयं राजा कृपया तान् ददर्शः गणेशानां जडस्थश्च शिवविष्णु मुखान् प्रभो स्वानन्दगे विमाने ये संस्थितास्ते शुभाशुभे योगरूपतया सर्वे दक्ष पश्यन्ति चाञ्जसा एतत्ते कथितं सर्व मैलस्य चरितं शुभं यः शृणोति स वै मर्त्यः भुक्तिं मुक्तिं लभेत् ध्रुवम्।